अष्टाध्यायी कक्षायां सर्वेषां स्वागतम्। येनाक्षरसमां नायमधिगम्यमहेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। आ इ उण ऋ लृक् ए ओङ् ऐ औच् हयवरट् लण् ञमगणनं जभै घडदश जबघडधश ख फ छ ठ त चटतौ कपै शससर् हल् इति माहेश्वराणि सूत्राणि। अथ प्रथमोऽध्यायः चतुर्थः पादः। वैष्णवि, आर् यू रेडी? वैष्णवि वंदर। आकडाराधे का संज्ञा। आकडाराधे का संज्ञा। आकडाराधे का संज्ञा। विप्रतिषेधे। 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 परं कार्यम्। परं कार्यम्। परं कार्यम्। यूस्त्रियाख्यौ नदी। यूस्त्रियाख्यौ नदी। यूस्त्रियाख्यौ नदी। न नेयंग। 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 वंग। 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 स्थानावस्त्री। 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 वामी। वा वामी। वामी। नीति ह्रस्वश्च। नीति ह्रस्वश्च। नीति ह्रस्वश्च। शेषोघ्यसखी। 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 उत्तमं। पतिस्समास एव। पतिस्समास एव। पतिस्समास एव। षष्ठीयुक्तश्चन्दसि वा। षष्ठीयुक्तश्चन्दसि वा। षष्ठीयुक्त षष्ठीयुक्तश्छन्दसि वा। षष्ठीयुक्तश्छन्दसि वा। ह्रस्वल्लघु। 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 संयोगे गुरु। संयोगे गुरु। संयोगे गुरु। दीर्घञ्च। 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 यस्मात् प्रत्ययविधिः। यस्मात् प्रत्ययविधिः। यस्मात् प्रत्ययविधिः। तदादिप्रत्ययेङ्गम्। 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 सुप्तिङन्तं पदम्। सुप्तिङन्तं पदम्। सुप्तिङन्तं तिङन्तं पदम्। नह्क्ये। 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 सिति च। सिति च। सिति च। स्वादिषु। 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 असर्वनामस्थाने। असर्वनामस्थाने। असर्वनामस्थाने।
स्वादिश्व सर्वनामस्थाने स्वादिश्व सर्वनामस्थाने स्वादिश्व सर्वनामस्थाने यचिभम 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 तसौ मत्वर्थे तसौ मत्वर्थे तसौ मत्वर्थे अयस्मयादीनि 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 छन्दसि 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 बहुषु बहुवचनम् बहुषु बहुवचनम् बहुषु बहुवचनम् द्वेकयोः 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 द्विवचनैकवचने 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 कारके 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 ध्रुवमपाये पादा ध्रुवमपाये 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 अपादानम् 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 भीत्रार्थानाम् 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 भयहेतुः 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 पराजेरसोढः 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 वारणार्थानाम् ईप्सितः वारणार्थानाम् ईप्सितः वारणार्थानाम् ईप्सितः अन्तर्धौ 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 येनादर्शनम् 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 इच्छति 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 आख्यातोपयोगे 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 जनि क्षम्यताम् जनिकर्तुः प्रकृतिः जनिकर्तुः प्रकृतिः जनिकर्तुः प्रकृतिः एवं न वक्तव्यं जनिकर्तुः प्रकृतिः जनिकर्तुः प्रकृतिः जनिकर्तुः प्रकृतिः भुवः प्रभवः भुवः प्रभवः भुवः प्रभवः कर्मणा यमभिप्रैति कर्मणा यमभिप्रैति कर्मणा यमभिप्रैति ससंप्रदानम् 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 रुच्यर्थानाम् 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 प्रीयमाणः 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 श्लाघ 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 हनुंग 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 स्था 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 शपाम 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 नीप्स्यमानः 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 श्लाघ्नु श्लाघ्नुं स्था शपाम श्लाघ्नुं स्थाशपाम् श्लाघ्नुं स्थाशपाम् नीप्स्यमानः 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 धारेरुत्तमर्णः
धारेरुत्तमर्णः धारेरुत्तमर्णः स्पृहेरीप्सितः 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 क्रुधद्रुहेर्ष्या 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 असूयार्थानाम् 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 यं प्रतिकोपः यं प्रतिकोपः यं प्रतिकोपः क्रुधद्रुह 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 क्रुधद्रुहोः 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 उपसृष्टयोः कर्म उपसृष्टयोः कर्म उपसृष्टयोः कर्म राधीक्ष्योः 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 यस्य विप्रश्नः यस्य विप्रश्नः यस्य विप्रश्नः प्रत्यङ्भ्याम् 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 श्रुवः पूर्वस्य कर्ता श्रुवः पूर्वस्य कर्ता श्रुवः पूर्वस्य कर्ता अनुप्रतिगृणश्च अनुप्रतिगृणश्च अनु अनुप्रतिगृणश्च सो एतत् मध्ये मध्ये सूत्राणि लघु लघु सूत्राणि सन्ति अतः किञ्चित् वेगेन गच्छति परन्तु तृतीयपादस्य अपेक्षया तृतीयपादः चतुर्थपादः सुलभं वर्तते इति मम अभिप्रायः अस्तु पश्यामः कथं छात्राः जनाः सर्वे कथं तत्र कण्ठस्थीकरणं कुर्वन्ति इति कृपया अभ्यासं कुर्वन्तु अद्यैव तत्र रेकार्डिङ्ग् सर्वं श्रुत्वा आडियो श्रुत्वा एकैकस्यापि सूत्रस्य पार्श्वे एव आडियो वर्तते तद् कृपया वेब्सैट् मध्ये गत्वा तद् क्लिक् कृत्वा शृण्वन्तु सर्वे कृपया तत् श्रुत्वा एकवारम् अभ्यासं पुनः कुर्वन्तु श्वः पुनः वक्तुं सुलभं भविष्यति इदानीं धन्यवादः वैष्णवी भगिनी अतीव समीचीनतया उक्तम् इदानीं सर्वेभ्यः इदानीं तत्र इदानीं के के वक्तुम् इच्छन्ति कं पादं वक्तुम् इच्छन्ति अवश्यं वक्तुं शक्यते तृतीयपादं वा द्वितीयपादं वा प्रथमपादं वा यत्किमपि यत्किमपि न उक्तं तद् वक्तुं शक्यते कृपया हस्तं प्रसारयन्तु इति प्रार्थये ये उक्तवन्तः तैः वक्तुं न शक्यते ये न उक्तवन्तः तैरेव हस्तः कृपया प्रसारणीयम् इति प्रार्थना वर्तते रूपसुधा भगिनी नमस्ते महोदय भवती किं वदति द्वितीयपादमपि 40 पर्यन्तं भवती उक्तवती 40 इल फुल्लम 40 इल ಅಂತ சொல்றோம் 41 ல ருபி யுக்தவதல ಅಂತ சொல்றோம் ஹா சோ பிரதம द्वितीय பாதஹ ஏகம்சம் 40 கி மஸ்தி காங்குடாதிப்யோ 40 அப்ரத்த ஏகால் பிரத்யய அப்ரத்த ஏகால் அப்ரத்த ஏகால் பிரத்யய தத்புருஷ சமானாதிகரண கர்மதாரய சமானாதிகரண கர்மத கரண தத்புருஷ சமானாதிகரண கர்மதாரய பிரதமாதிஷ்டம் கர்மதாரய கரண கர்மதாரய கரண கர்மதாரய அர்த்தவிசர்க்க கரண கர்மதாரண கர்மதாரய கரண கர்மதாரய பிரதமா பிரதமா நிர்திஷ்டம்
प्रथमानिर्दिष्टं समास उपसर्जनम् एकविभक्ति चापूर्व निपाते अर्थवद धातुर प्रथमानिर्दिष्ट अर्थवद धातुर प्रत्यय प्रातिपदिकम् कृत्तद्विध समासाश्च ह्रस्वो नपुंसके प्रातिपदिकस्य लुक्तद्वित लुकि गोस्त्रियो गोस्त्रियोरुपसज्जनस्य लुक्तद्वित लुकि इद गोन्याग लुक्युक्त लुपियुक्तवद् व्यक्तिवचने विशेषणानां च जातेः तदशिष्यं सम्या प्रमाणत्वात् लुक्योग्या प्रख्यानात् योगो योगकर्मणे योगप्रमाणे च तदभावे अदर्शनं स्यात् प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् कालोपसज्जने च तुल्यं जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् अस्मदो द्वयोश्च फल्गुनि प्रोष्ठपदानां च नक्षत्रे छन्दसि छन्दसि पुनर्वस्वोरेकवचनम् विशाखयोश्च प्रतिष्य पुनर्वस्वो नक्षत्रदन्ते बहुवचनमस्य द्विवचनं नित्यं सरूपाणाम् सरूपाणाम् एकशेष एकविभक्तौ ये वृद्धो यौना तल्लक्षणच्छेदेव विशेषः स्त्रीपुंवच पुमान् स्त्रीया भ्रातृपुत्रौ श्वश्रुद्भितृभ्यांश्च नपुंसकमनपुंसकेकवच्चान्यतरस्यां पिता मात्रा श्वश्रश्वश्रवा त्यदादीनि सर्वै नित्यं त्यदादीनि सर्वै नित्यं गो ग्राम्यपशुसङ्घेष्व ग्राम्यपशुसङ्घेष्वतरुणेषु स्त्री गाङ्कुटाद्युदुपदा धप्रृत्तश्छन्दसि पुनर्वसि गाङ्कुटाद्युदुपदा धप्रृत्तश्छन्दसि पुनर्वस्वोस्त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमोऽध्यायस्य द्वितीयः पादः तृतीय पाद भवत्या उक्तं धन्यवादाः गोविन्द महोदय गोविन्द गोविन्द महोदय प्लीज अनम्यूट युवर सेल्फ गोविंद राव महोदय नॉट एबल टू अनम्यूट सो वी हैव एक्सेस ऑन कॉल टू एम Can you unmute yourself, Tuyan? She went offline. Okay. Priya Bhagini. Namaskara Mahodaya. Dvitiya Pataka. Dvitiya Pataka. Priya. You have not told, huh? Yeah, I have not yet to. Okay, start. Gangudadipyonginigide vijayide vibhashorno sarvadhatukamapit asayyo kalitikite indhi bhavati pyamcha mruta mruta gutha kusha klisha vada vasatva ruda vida mrishagrahiswa vipritcha samscha iko jalle हलन्ताच्च लिङ्सि च वात्मनेपदेषु उश्च वागमघ हनस्सि च
यमो गन्तने विभाषो भयमने स्थाग्वो रिच्च नक्त्वा सेट् निष्टाशीं स्विदिमिदिक्ष्विति दृशग मृषस्ति दीक्षायाम् उद्बदाद्भावादिकर्मणोरण्यदरस्यां पूङ्क्त्वा च नोबदात्थ फान् दात्त्वा वन्दिलुञ्जिघृतश्च त्रिशिमृषिः कृशेः काश्यपश्य रलो व्यूपदाद्गलादेशंश्च ऊकालोजश्रवदीर्घप्लुतक अचश्च उच्चैरुदात्तक नीचैरनुदात्तक समाहारितक तस्यादिदमुदात्तमर्धह्रस्वम् एकश्रुतिदूरासम्बुद्धौ यज्ञकर्मन्न जपन्योङ्गः सामसु उच्चैस्तराम्बावषट्कारक विभाषाचन्तसि न सुब्रह्मण्यायां स्वरितस्य दूदात्तक देवब्रह्मणोरनुदात्तक उदा स्वरिदात् संहितायामनुदात्तानाम् उदात्तस्वरितपरस्य सन्नतरग अपृक्तये काल्प्रत्ययक तत्पुरुषः समानाधिकरणः कर्मधारयक प्रथमानिर्दिष्टं समासमुपसर्जनम् एकविभक्ति एकविभक्ति च पूर्वनिपाते अर्थवदातुरप्रत्ययप्रातिपदिकं लुपियुक्तवद्व्यक्तिवच लुपियुक्तवच्च ह्रस्वो नपुंसके प्रातिपदिकस्य गोस्त्रियोरुपसज्जनस्य लुप्तस्थितलुकि इद्गोन्याक लुभियुक्तवद्व्यक्तिवचने विशेषणाञ्चाजादे तदशिष्यं संख्याप्रमाणत्वात् लुभ्योगात् प्रज्ञानात् योगप्रमाणे च तदभावे दर्शनं स्यात् प्रधानप्रत्ययार्थवचनमन्यस्त वचनमन्यास्य प्रमाणत्वात् कालो एकनिमिषं प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् प्रधानप्रत्ययार्थवचनमन्यस्तान्यप्रमाणत्वात् कालोपसर्जने च तुल्यम् जात्याख्यायामेकस्मिन् बहुवचनस्य मन्यस्तरस्याम् अस्मदो द्वयोश्च फल्गुणिष्टपदानां च नक्षत्रे चन्तसि पुनर्वश्वोरेकवचनं विशाखयोश्च तिष्य पुनर्वश्वोर्नक्षत्रद्यन्त्रे बहुवचनस्य द्विवचनं नित्यम् सरूपाणामेकशेष एकविभक्तौ वृद्धो यूना तल्लक्षणाश्चेदेव विशेषक स्त्रीपुंवच्च पुमान् स्त्रिया भ्रातृपुत्रौ स्वसृदुहि दृप्यां नपुंसगमननपुंसकेनैकवच्चाशान्यस्तरस्यां पिता मात्रा श्वशुरश्वश्रा यदादीनि सर्वैर्नित्यं राम्यपशुसङ्गेष्वधरणेषु स्त्री गाङ्गुडादुपदात्पृक्तस्ति चन्तसि पुनर्वश्वोस्त्रयोदशो इति पाणिनीयसूत्रपाठे प्रथमाध्याये द्वितीयपादक बहवः जनाः अद्य हस्तं प्रसारितवन्तः स्वाति सङ्गीताराव् टैम् इस् अप् दट् इस् वै ऐ एम् अनेबल् टु आस्क् यू ऐ विल् श्वः अवश्यं पृच्छामि कृपया क्षम्यताम् अन्ये जनाः उमा भगिनी
Meena Bhagini. Then we have others, Netra. So all these people at 2 AM, all these people I will ask tomorrow, please. We will have only 10 minutes after we do the fourth pada. In the 10 minutes, two or three people can tell at the most. Let us, but we keep on practicing anyway. We have lot, we have more time to, we have lot more sutras to go and we have lot of time. So kindly, kripaya abhyasam kurvantu iti prathe. Kindly do practice the sutras. I understand your enthusiasm to tell the sutras in the class. I would fully appreciate that. Thank you very much. Dhanyavadaha.